वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्यास्योस्तन्नमामि गजाननम् व्यासः पराशरमुनोऽपि परिस्थितेऽपि साक्षात् स्वयं मधुहरोऽपि यमेव वव्रे आचार्यमद्भुतगुणोत्करराजमानम् तय्याज्ञवल्क्य गुरुमेव सदा नतोऽस्मि वन्देऽहं मङ्गलात्मानं भास्वन्तं वेदविग्रहम् याज्ञवल्क्यं मुनिश्रेष्ठं जिष्णुं हरिहरप्रभं जितेन्द्रियं जितक्रोधं सदा ध्यानपरायणम् आनन्दनिलयं वन्दे योगानन्दमुनीश्वरम् प्रणम्याद्यन्दिनमणि योगेश्वर शिरोमणिम् सर्वज्ञय्याज्ञवल्क्यं तच्छिष्यं कात्यायनं मुनिम् वेदान्तवेद्यं सकलागमद्यं दयासुधा सिन्धुमनन्तरूपम् श्रीयाज्ञवल्क्यं परिपूर्णचन्द्रं श्रीमद्गुरुं नित्यमहन्नमामि याज्ञवल्क्यसमारम्भां कण्वाचार्यादिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् भानुगुप्ता यातयामं वेदमानीय यो भुवि अध्यापयत्कण्वमुख्यान् तस्मै वेदात्मने नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिग्रह हवामहे प्रियाणां त्वा प्रियपतिग्रह निधीनां त्वा निधिपतिग्रह हवामहे वसो नमः। श्रीमहागणपतये नमः। पावकानः सरस्वती यज्ञं वष्टुधिया वासुः चोदयित्रे सोनृतानां चेतन्ते सुमतीनां यज्ञं दधे सरस्वती महो अर्णः सरस्वती प्रचेतयति केतुना धियो विश्वाविराजते। श्रीमहासरस्वत्यै नमः। ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमन्यव उतोत ईशावे नमः। बाहुभ्यामुतते नमः। या ते रुद्र शिवा तनूरघोरापापकाशिनी तया नस्तन्वासन्ता मया गिरीशन्ताभिचाकशीः यामिषुं गिरिशन्तहस्ते बिभर्षस्तादे शिवाङ्गेरित्रताङ्कोरुमाहिग्रसीः पुरुषं जगाते शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वविज्जगाद यक्ष्मग्र सुमना अध्यावोचदधिवक्ता प्रथमो दैव्योऽभिषके अहेग्यश्च जम्भयन् सर्वाश्च यातु धान्यो धरातीः परासुवा असौ यस्ताम्रो अरुण उत बभ्रुस्सु मङ्गलाः ये चैनग्र रुद्रा अभितो दिक्षु श्रिता सहस्रेण इमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन्नदृश्रन्नुदहार्यस्य दृष्टो नमोऽस्तु नीलग्रीवाय सहस्राक्षाय विभुषे अथो ये अस्य सत्त्वानोऽहङ्केभ्यो करन्नमः प्रमुञ्च धन्वानस्त्वमुभयोरार्त्योर्ज्या याश्च ते हस्त इषावः पराता भागवो वप विज्यं धनोक्तपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य या इषाव आभुरस्य निषङ्गधिः परेते धन्वानो हेतिरस्मान् रेणक्तो विश्वताः अथो य एषु धिस्तवारे अस्मन्निधे हितम्
याते हेतुर्मीणुष्टमहस्ते बभूवाते तयास्मान् विश्वतस्त्वमा यक्ष्मया परे भुज अवतत्यधनुष्वर्ग सहस्राक्षसते शुभे निशीर्या शल्यानां मुखा शिवो नः सुमना भव नमस्तायुधायानातताय धृष्णवे उभाभ्यामुतते नमो मानो महान्तमुतमानो अद्भकन्मान उक्षन्तमुतमान उक्षितम् मानो वधेः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररेरिषः मानस्तो केतना ये मान आयुषि मानो गोषु मानो अश्वेषु मानो वीरान् रुद्रभामिनो वधीर्हविष्मन्तः सदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पताये नमो नमो भ्यः पशूनां पताये नमः नमः षष्टिञ्जाराय त्विषेमते पथीनां पताये नमो नमो हरिकेशायोपवीतिने नमो बभ्रुषाय व्याधिनेन्द्राणां पताये नमो नमो भवस्य जगातां पताये नमः नमो रुद्राय ततायने क्षेत्राणां पताये नमो नमः सूताय यैवराणां पताये नमः नमो रोहिताय स्थपताये वृक्षाणां पताये नमो नमो पारिवस्कृतायौषाधीनां पताये नमः नमो मन्त्रिणे वाणिजाय कक्षाणां पताये नमो नमः उच्चैर्घोष क्रन्दयाते पत्नीनां यथा यथावते सत्त्वानां पताये नमो नमः सहामानाय निर्व्याधिना आव्याधिने पताये नमः नमः ककुभाय निषङ्गिणे स्तेनानां पताये नमो नमो विचेरवे परिचरायारण्यानां पताये नमः नमो वञ्चाते परिवञ्चाते स्थायूनां पताये नमो नमो निषङ्गिणां पताये नमः नमस्रकायुभ्यो जिहार्ग सद्भ्यो मुष्कदां पताये नमो नमो पताये नमः नमः उष्णीषणे गिरिचराय कुलुञ्चानां पताये नमो नमः इषुमध्यो धन्वायुभ्यश्च वो नमः नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमः नमः शयानेभ्यः आसीनेभ्यश्च वो नमो तिष्ठद्भ्यो धावद्भ्यश्च वो नमः नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो स्वापतिभ्यश्च वो नमः नमः आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगानाभ्यस्तेभ्यश्च वो नमः नमो गणेभ्यो गणपातिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातापतिभ्यश्च वो नमः नमो वृत्सेभ्यो वृत्सापतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमः नमः क्षत्रेभ्यः संग्रहेतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमः नमो निषादेभ्यः पुल्लिष्टेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमः नमः स्वभ्यः स्वपादिभ्यश्च वो नमो नमो भवाय च पशुपताय च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्तकेशाय च नमः
सहस्राक्षाय च शतधन्वाय नमो गिरिशयाय च क्षितिविष्टाय च नमो बेहुष्टामाय च शोभते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षि नमो वृद्धाय च समृद्धे च नमो ग्रियाय च प्रथमाय च नमो औषवे च जिराय च नमः शीघ्रियाय च नमो ऊर्म्याय च वस्वन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्ध्याय नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय नमः श्लोक्याय च वसान्याय च नमः उर्वर्याय च कल्याय नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय नमः आशुषेनाय च सुदाथाय च नमः शूराय च भेदिने नमो बिल्बिने च कवचिने च नमो वर्मिणे च मरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च धृष्टवे च प्रमृषाय च नमो निषङ्गिने च सुधिमते च नमस्तीक्ष्णेशाने च युधिने च नमः स्वायुधाय च सुधन्वाने च आय च नमः कात्याय च नीत्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमः ईध्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ष्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्करे च भीमाय च नमो अग्रे बधाय च दूरे बधाय च नमो हन्त्रे च हनीयसे नमो वृक्षेभ्यो हरिकेशेभ्यो नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च नमः पार्याय च मौर्याय च नमः प्रतराणाय चोत्तराणाय च नमस्तीर्थ्याय च कूल्याय च नमः षष्ठ्याय च फेर्याय नमः सिकत्याय च प्रभात्याय च नमः किग्गाशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तिने च नमः हिरण्याय च प्रपथ्याय च व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृद्याय च निवेश्याय च नमः काट्याय नमः शुष्याय च हरित्याय च नमः पाग्सव्याय च रजस्याय च नमो लोप्याय च लप्याय च नमः ऊर्ध्याय च सूर्याय च नमः पर्णाय च वर्णशदाय च नमः उद्गुरमानाय च भिघ्नते नमः आखिदते च प्रखिदते च नमः इषुकभ्यो धनुष्भ्यश्च नमो नमः नमो वक्तिरिकेभ्यो देवानाग्रहृदायेभ्यो नमो नमो वीक्षणकेभ्यो नमः आनिर्हतेभ्यः द्राक्षे अन्धासस्पदे दरिद्रनीला लोहिता आसां प्रजानामेषां पशूनां माधेर्मोरोन्मोच तमसेकपर्दिने क्षयद्वीराय प्रभायामहे मतीः यथा शमसद्विपदे चतुष्पदे विश्वं पुष्टग्रामे अस्मिन्नानातुरम् याते रुद्र शिवा तनो शिवा विश्वाहा भेषजी शिवरतस्य भेषजी तया नो जीवसे परिणो हेति रुद्रस्य वृज्यात् परित्वेषस्य दुर्मतिर्मही अवस्थिरा मघवद्धस्तनुष्वमेघ्रस्तोकायतनायाय विला गेहुस्तम शिवा तम शिवो न सुवना भव परमे वृक्ष आयुधं निधाय कृत्तिं वसाद आचारतिना हेतयोर्न
यमस्मन्निवापन्तु ताः सहस्राणि सहस्रशो भावोस्तव तासावीशानो भगवः पराचीनो मुखादिभिः असंख्याता सहस्राणि ये रुद्रा अधिभूत्यात् एषा अग्रा सहस्रयोजने बधन्वानि तन्मसि भवा अधि एषा अग्रा सहस्रयोजने बधन्वा नीलग्रीवाश्रुतिकण्ठादिवग्र रुद्रा उपश्रुताः एषा अग्रा सहस्रयोजने बधन्वानि तन्मसि नीलग्रीवाश्रुतिकण्ठाः सर्वा अधक्षामाचराः एषा अग्रा सहस्रयोजने बधन्वानि तन्मसि ये वृक्षेषु सस्पिञ्जाना नीलग्रीवा विलोहिताः एषा अग्रा सहस्रयोजने बधन्वानि तन्मसि ये भूतानामधिपतयो विशिखा सप्तपर्दिनाः एषा अग्रा सहस्रयोजने बधन्वानि तन्मसि आयुर्युधाः एषा अग्रा सहस्रयोजने बधन्वानि तन्मसि ये तीर्थानि प्रचरन्ति श्रुताः साधिसङ्गिनाः एषा अग्रा सहस्रयोजने बधन्वानि तन्मसि ये मेषु विविध्यन्ति पात्रेषु पिबतोजनान् एषा अग्रा सहस्रयोजने बधन्वानि तन्मसि य एतावन्तश्च भूया अग्रासस्य दिशो रुद्रावीतस्थिरे एषा अग्रा सहस्रयोजने बधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो ये दिवि येषां वर्षदिशामः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर् तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु तेयं विस्मयश्च नोद्वेषितमे साञ्जम्भे गर्भः नमोऽस्तु रुद्रेभ्यो ये तरिक्षे ये संवात इषामः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु तेयं विस्मयश्च नोद्वेषितमे शान्तम्भे दद्मः नमोऽस्तु रुद्रेभ्यो ये पृथिव्या ये सामन्नविषामः दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु तेयं विस्मयश्च नोद्वेषितमे शान्तम्भे दद्मः ॐ नमो भगवते रुद्राय इमग्रस्त नमोर्जस्वन्तं दयापान् प्रवेदमग्ने सलिलस्य उत्सञ्जुषस्व शतधारमर्वान् समुद्रियज्ञ सदा नमामीशस्व घृतं ये वीक्षे घृतमस्य योनिर्घृते श्रुते घृतं वस्य धाम अनुष्वधमावाहमादयस्व स्वाहा समुद्रादोर्निर्मधुमौ उदारदुभाग्यशुनासमामृतत्वमानट घृतस्य नाम गोप्य यदस्ते जिह्वा देवानामृतस्य नाभि वयं नाम प्रब्रावाम घृतस्यास्मिन् यज्ञे धारयामा नमो उपब्रह्मा श्रीरवक्षस्य मानन्दतुशृङ्गो भवेत् गौर एतत् चत्वारि शृङ्गात्रयो अस्य पादाब्जे शीर्षे सप्तहस्तासो अस्य बद्धो वृषभोरोरवीति महादेवो मर्त्याौ आदिवेश हृदारिकं परिभिर्गोप्यमानङ्गवी देवासो घृतमन्वारिन्दन् इन्द्र एकग्रसूर्य एकं दजान वेदादेकग्रस्वधयानिष्टा चक्षुः एता अलेशन्ति हृद्यात् समुद्रात् शतव्राजारि पुनानावचक्षे हिरण्ययो वेतसो मध्या आसात् सम्यक् श्रावन्ति सवितो दधेना अन्तर्हृदा मनसा पूयमानाः एते अल्लेशन्त्योर्मयो घृतस्य मृगा इव क्षिपणोरीशात् सिंहारिव प्राध्वरेशो घनासो वातप्रलियः पतयन्ति यक्वाः घृतस्य धारा अरुषोणभाजिकाष्ठाभिन्दन्नः अभिप्रावन्त समाने वयोषा कल्याण्यस्मयामानासो अग्नि
घृतस्य धारा समिधान संतताजुषाणो हवेयति कन्या इव महतु मे तवाओ अंजन्जाना अभिचातसीमि यत्र सोमः सूयते यत्र यज्ञो घृतस्य धारा अभितत्पावन्ते अभ्यर्षत सुश्रुतिं गद्यामाजिमस्मासु इमै यज्ञन्नायत देवतानो घृतस्य धारा मधो मत्पवन्ते धावन्ते विश्वभुवानमधिश्रितमन्तः सामुद्रे हृद्यन्तरायुषि अपामनीके समिचेय आभृतस्तमश्याम मधुवन्तन्त ऊर्मि वाजश्च मे प्रसवश्च मे प्रयातिश्च मे प्रसेतिश्च मे भेतिश्च मे क्रतुश्च मे स्वरश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे यज्ञेन कल्पन्ता प्राणश्च मे पानश्च मे व्यानश्च मे सूत मे चित्तञ्च आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे यज्ञेन सहस्रम आत्मा च मे तनुश्च मे शर्मा च मे वर्मा च मे गानि च मे स्थिर च मे अरोग्यश च मे शरीराणि च आयुष्य मे जरा च मे यज्ञेन कल्पन्ता जैष्ठ्यं च महाधिपत्यं च मे मन्युश्च मे भामश्च मे अमश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्षिमा च द्राघिमा च मे वृद्धं च मे सत्यं च मे श्रद्धा च मे जगत् च मे धनं च मे विश्वं च मे महत् मे क्रीडा च मे जातं च मे दृश्यमानं च मे सूक्तं च मे सुकृतं च मे यज्ञेन कल्पन्ता वित्तं च मे वेद्यं च मे भूतं च मे भविष्यत् च मे सुगं च मे सुमध्यं च मरुद्धं च मरुद्धिश्च मे क्लप्तं च मे क्लप्तिश्च मे मतिश्च मे सुमतिश्च मे यज्ञेन कल्पन्ता यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं शीलं च मे रयश्च मे सूश्च मे प्रसूश्च मे यज्ञेन कल्पन्ता सञ्च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रवीणं च मे भद्रं च मे श्रेयश्च मे यज्ञेन कल्पन्ता ऊर्जा मे सोडता च मे पयश्च मे घृतं च मे मधु च मे सन्धिश्च मे समेश्च मे विशिष्ट मे वृष्टिश्च मे जैत्रं च औद्भिज्यं च मे यज्ञेन ऋतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुक्तं च मे नमित्रं च मे भायं च मे सुगं च मे शयानं च मे सुषाश्च मे सुदिनं च मे यज्ञेन रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभुचा मे प्रभुचा मे पूर्णं च मे पूर्णकारं च मे यावं च मे क्षेमं च मे नं च मे क्षुच्च मे यज्ञेन विहयश्च मे यवाश्च मे मासाश्च मे तुलाश्च मे मुद्राश्च मे खल्वाश्च मे प्रियङ्गावश्च मे नामश्च मे श्यामाकाश्च मे अस्माच मे मृत्तिका च मे हिरण्यश्च मे पर्वताश्च मे विकाताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे तपो च मे श्यामं च मे लोहं च मे यज्ञेन कल्पन्ता अग्निश्च आपश्च मे दीर्घश्च ओषाधयश्च मे कृष्णपत्स्याश्च मे कृष्णपत्स्याश्च मे ग्राम्याश्च पशवा आरण्याश्च मे वित्तं च मे वित्तिश्च मे वसो च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे यामश्च मे इत्या च मे गतिश्च मे यज्ञेन सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे विद्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे त्वष्टा च मरुतश्च मे इन्द्रश्च मे
विश्वे च मे देवा इन्द्रस्य मे द्यौश्च म इन्द्रस्य मे समाश्च म इन्द्रस्य मे नक्षत्राणि च म इन्द्रस्य मे दिशश्च म इन्द्रस्य मे यज्ञेन अग्रशुश्च मे रश्मिश्च मे दाभ्यश्च मे धीमतिश्च मे उपाग्रशुश्च मे तर्यामश्च म इन्द्रवायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे यज्ञेन कल्पन्ता आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्पतीयाश्च मे निष्के सावित्रश्च मे सारस्वतश्च मे पार्थिवतश्च मे हार्योदरश्च मे स्मृतश्च मे चमसाश्च मे वायव्यां च मे द्रोणकलशश्च मे यामानश्च मे भिषवाणे च मे भूतभृच्च महाधमनीयश्च मेघश्च मे बर्हिश्च मे स्वजाकारश्च मे बभृतश्च मे यज्ञेन अग्निश्च मे घर्मश्च मे अर्कश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दीपिश्च मे दितिश्च मे द्यौश्च मे इंद्रायश्चक्रारयोदिश्च मे लोकञ्चामृतवश्च मे अहोरात्रे ऊर्वश्चि मे बृहद्दशन्तरे च मे एकाच मे तिस्रश्च मे पञ्चाच मे सप्तच मे नवाच मे एकादश मे त्रयोदश मे पञ्चादश मे सप्तदश मे नवादश मे सतिश्च मे एकाविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च पंचाविंशतिश्च मे पंचाविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवाविंशतिश्च मे एकत्रिंशच्च मे चतस्रश्च मे शौच मे द्वादश मे षोडश मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे प्रेमीचा मे नित्यवाचा मे नित्योहीचा मे पंचादश मे पंचावीचा मे त्रिवत्सश्च मे त्रिवत्साचा मे तुर्यवाचा मे तुर्योहीचा मे यज्ञेन कल्पन्ता पश्चवाचा मे पश्चौहीचा मे ऋषभश्च मे वेहश्च मे नड्वाग्श्च मे धेनुश्च मे यज्ञेन कल्पन्ता वाचाय स्वाहा प्रसवाय स्वाहा कृतवे स्वाहा वसावे स्वाहा अन्हे मुग्धाय स्वाहा मुग्धाय वैनग्शिलाय स्वाहा विनग्शिला आन्त्यायनाय स्वाहा त्याय भौवनाय स्वाहा भुवनस्य पतये स्वाहा प्रजापतये स्वाहा इयन्ते रान्मित्राय यन्तासि यमानः ऊर्जे विश्वेत्वा प्रजानां पादेवत्याय आये यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्त्रयी यज्ञेन कल्पतां वाग् यज्ञेन कल्पतां मनो यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां पृष्ठै यज्ञेन ब्रह्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां यज्ञेन कल्पतां सोमश्च यजुश्च रक्तसामा च बृहच्च रथन्तरञ्च स्वर्गे वा अगन्मामृता अभूम प्रजापते प्रजा अभूमवे स्वाहा सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमान् भवोद्भवाय नमः वामदेवाय नमो
आय नमो कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ वयज्ञसोमव्रतेत प्रजावन्तः सचेमहि एष ते रुद्रभागः सहस्वस्राम्येकया तञ्जोषस्व एष ते रुद्रभाग आकुस्ते पशुः अवा रुद्रमादे मत्यमादेवन्त्रियम्बकम् यथा नो वस्या सस्करद्यथा न श्रेया सस्करद्यथा नो भेषजमासि भेषजं गवेश्वाय पुरुषाय भेषजं सुगं भेषाय देश्यै त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धानान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकै यजामहे सुगन्धिं पातिवेदानम् उर्वारुकमिव बन्धानादितो मुक्षीयमामृताः एतेन रुद्रावसेन परो मूजावतोतीः अवातत धर्मापिना कामसकृत्ते मासा अहिग्रासन्नः शिवः शान्तोतीः अश्विना तेजसा चक्षुः प्राणेन सरस्वती वाचेन्द्रो बलेनेन्द्रायुधेन्द्रियम् गोमदूषुणा सत्याश्वावद्यातमश्विना वर्ते रुद्रा नृपाय्यम् नयत्परो नान्दारादधर्षद्वृषन्वसु दुःशग्र सोमर्त्यो रिपुः तान आवोर्हमश्विना रयन्ति सञ्जा सन्दृशम् भिष्यामरिभोविदम् पावकानः सरस्वती वाजेभिर्भागिनीमती यज्ञम् वस्तु धिया वासुः चोदयित्रे सोनृतानां चेतन्ते यज्ञम् दाधे सरस्वती महो अर्णः सरस्वती प्रचेतयति केतुना धियो इन्द्राया हि चित्रभानो सुता इमे त्वायवाः अन्येभिस्तना पूतासाः इन्द्राया हि धिये शिखो विप्राजूतः सुतावातः उपब्रह्माणि माघताः इन्द्राया हि तूतो जान उपब्रह्माणि हरिवः सुतेजाधिश्वनश्चराः अश्विना पिबतां मधु सरस्वत्या सजोषासा वृत्रः जुषन्ताग्र सौम्यं मधु अयं पुरो भुवस्तस्य प्राणो भौमायनो वा सन्तः प्राणायिनः गायत्री वा सन्ति गायत्र्यै गायत्रं गायत्रादो भाग्यशुरो त्रिवृतो रथन्तरम् वसिष्ठ ऋषिः प्रजापति गृहीतया त्वया प्राणम् आमि प्रजाभ्याः अयं दक्षिणा विश्वकर्मा तस्य मनो वैश्वकर्मणः ग्रीष्मो मानसस्तृष्टुग्रैष्मी तृष्टुभस्वारग्रस्वारादन्तर्यामोऽन्तर्याम पञ्चदशात् बृहत् भरद्वाज ऋषिः प्रजापति गृहीतया त्वया मनो अयं पश्चाद् विश्वव्याचास्तस्य चक्षुर्वैश्वव्यचसन्
वर्षाश्चाक्षुष्यो जगति महर्षि जगत्यारिक्सामृक्सामात् शुक्रः सप्तदश सप्तदश वै रूपम् जमदग्निर्ऋषिः प्रजापतिगृहीतयात्मया चक्षुर्गृह्णामि इदमुत्तरात् स्वस्तस्य श्रोत्रज्ञ सौमम् शरच्छ्रौत्र्यानुष्टुप्सारदी अनुष्टुभा ऐरमैरान् मन्थे मन्थिना एक विग्रसाद् वैराजम् विश्वामित्र ऋषिः प्रजापतिगृहीतयात्मया श्रोत्रम् गृह्णामि प्रजा इयमुपरि मतिस्तस्यैवात्या हेमन्तो वाच्यः पन्तिर्हैमन्ति पन्ते निधनावन्निधनामताग्रयणाग्रयणात्रेणवत्रयस्त्रिग्गसाभ्याग्रसापरैमते विश्वकर्म ऋषिः प्रजापतिगृहीतयात्मया वाचं गृह्णामि लोकं प्रेणता अस्येन्द्रं विश्वाः ईशावास्यामिदग्रसर्वैयत्किञ्च जगत्यान् तेन भुञ्जे सामाग्रे झक्कस्य स्विद्धनम् कुर्वन्नेवेह कर्माणि जिजीविषेच्छतग्रसमाः एवं पयिनान्यचेतोऽस्ति न कर्मा लिप्यते नरे आसुर्यानामते लोका अन्येन तमसा प्रेताः तार्जस्ते प्रेत्याभिगच्छन्ति ये के चात्महनो अनेजते कर्मणा सोजनी यो नैनद्देवा आत्मभन्वोर्भवर्षाते तद्धावातोऽन्यानत्येति तिष्ठत्तस्मिन्नपो वा तरिष्वाधानि तदेजति तन्ने जाति तद्दूरे तद्वन्तिके तदन्तरस्य सर्वस्य तदु सर्वस्यास्य बाह्यकः यस्तु सर्वाणि भूतान्यात्मन्नेवानुपश्याति सर्वभूतेषु चात्मानन्ततो न विजुगुप्सते यस्मिन् सर्वाणि भूतान्यात्मैवाभूद्विजानतः तत्र को मोहः कः शोकः एकत्वमानुपश्यातः सपर्यागात् शुक्रमाकायमो व्रणवस्नादिरक् शुद्धमपापविद्धम् कविर्मानीषि पारिभो स्वायम्भोर्या छातच्छतोऽर्थाव्यादधाच्छाश्वतेभ्यः समाभ्यः अन्धन्तमः प्रविशन्ति ये विद्यामुपासते ततो भूया इमते तमो य अन्यदेवाहुर्विद्ययान्यदाहुरविद्यया इतेषु श्रुमधीरानायेनस्तद्वेदक्षिणे विद्याञ्च यस्तद्वेदो भयग्रसः अविद्यया मृत्युं तीर्त्वा विद्यया कृतामश्नुते अन्धन्तमः प्रविशन्ति ये सम्भोतिमुपासते ततो भूया इमते तमो य उसम्भूत्याग्र अन्यदेवाहुः सम्भवादन्यदाहुरसम्भवात् इतेषु श्रुमधीरानायेनस्तद्वीतचक्षिरे सम्भोतिं च विनाशं च यस्तद्वेदो भयग्रः विनाशेन मृत्युं तीर्त्वा सम्भोत्यामृतामश्नुते हिरण्मयेन आत्रेण सत्यस्यामेकं मुखम् तत्त्वं पोषण्यपावेनु सत्यधर्माय दृष्टये पोषण्येकर्षेयमसूर्यप्राजापत्यभ्यो हरश्मि समोहते जो यत्ते रूपं कल्याणतमं तत्ते पश्यामि योऽसा वसौ पुरुषः सोऽहमस्मि वायुरनिलममृतमथेदं भस्मान्तग्रशरीरम् ॐ क्रतो
स्मार क्रतो स्मर कृतज्ञ स्मार अग्नेन यासुपचाराये अस्मान् विश्वानि देव युयोध्यस्मज्जोहरानमेनो भूयिष्ठान् तेन वा उक्तिं विधेम घृतकौशिकः पाराशर्यायणात् पाराशर्यो जातो कन्यासुरायणात्रयास्ताच्चासुरायणस्त्वैव रौपजन्धने भारद्वाज आत्रेयो गौतमो भात्स्य शाण्डिल्य कैशोर्य कुमारहारिका गर्भे गौण्यो वत्सरपातो भाद्रमः पथः सौभरात् सौभरो यास्याङ्गिरस आभूते परमेष्टि ब्रह्म स्वयंभू ब्रह्मणे नमः। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो नमो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि। ओम ब्रह्मैवाहमस्मि। हरिः ओम।